पुरुषे जगत्प्रसृतिस्थितिनाथहेतवे त्रयीमयमेतिलात्मदारिणे विरिञ्चि नारायणि शङ्करात्मने ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जाग्रतो दृष्ट्या युद्धाय समुपस्थितं दैवतश्च समागम्य दृष्टुमव्यागतोरणम् उपागम्य रविग्रामं अगस्त्यो महवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वानिरम्भस्य समरे विजयश्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्भागमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयेश्वरस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मकोऽशं तेजस्वी रश्मिपावनः एष देवासुरागणान् लोकान् पाति तपस्विभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो गणकालो यमः सोमयपाम्पतिः पितरो वसुसाद्य विश्विनो मारुतो मनुः वायुर्वह्निः प्रजापणः ऋतुकर्ता प्रभाकरः आदित्यः सूर्य खगपूषा गगस्त्रीमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हरिवर्षशस्राचि सप्तशक्तिर्मिर्चिमान् तिमिरोर्गणगणसम्भुः पश्चामार्दण्डकोंसुमान् हिरण्यगर्भशिशिरा तपनो भास्करो रविः अग्निगर्भोदिते पुत्र शङ्खं शिशिरानाशनः व्योमनादसमो वेदी भृग्यजो समपारगः घनावृष्टिरपां मित्रः विन्द्यवीतिप्लवङ्गमः आतपिमण्डलिभुजुः पिङ्गलः सर्वतापनः कलिद्वश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रग्रहधारणम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तुते नमः पूर्वाय गिरये पश्चिमाग्राये नमः ज्योतिर्गणानां पतये विघ्नाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंग